पूर्णमिदं पूर्णात् पूर्णमुदच्छते पूर्णश पूर्णमादाय पूर्णमेवावशिष्यते मनोबुद्ध्य अहङ्कारं चिता नाहं न ना च श्रोतजिह्ने न च ग्रा न च व्योम भूर्वी न तेजो न वायुचिदानन्दरूपः शिवोऽहं शिवोऽहम् न च न च प्राणसंनो नवे पञ्चवायुनर्वासाप्तधातो न वा पञ्चकोश नवाक्पाणिपादो न चिदानन्दरूपं शिवोऽहं शिवोऽहं न मे द्वेषरागो न मे लोभमोहो मदो नैव मे नैव मास्तर्यभावम् न धर्मो न चार्थो न कामो न मोक्ष चिदानन्दरूपः शिवोऽहं शिवोऽहं न पुण्यम्